ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरिवन्तोऽष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उत्तरकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 12 पाठाः गतपाठाः प्रवृत्तः। अस्मिन् 12 पाठे तत्र सर्वादौ अस्माभिः सूत्रं पठितं संज्ञायां समजनिषदनिपतमनविदशूञ् शीं भ्रीङ्णः इति। तत्र समजादिभ्यः स्त्रियां भावादौ क्यप् स्यात् स च उदात्तः संज्ञायाम् इति सूत्रस्य अर्थः दृष्टः। तत्र वार्तिकं पठितम् अजेः क्यपि विभावः नेति वाच्यम् इति। समजन्ति अस्याम् इति समज्या सभा, निषीदन्ति अस्याम् इति निषद्या आपणः, निपतन्ति अस्याम् इति निपत्या पिच्छिला भूमिः, मन्यते अनया इति मन्या गलपार्श्वशिरा, विदन्त्यनया विद्या, सुत्या अभिषवः, शय्या भृत्या इत्यार्थात् शिबिका, ईयते अनया इति शिबिका इति। इमानि उदाहरणानि तत्र दृष्टानि। ततः क्रियः शच इति अग्रिमं सूत्रं पठितं। तत्र उक्तं यत् क्रियः इति योगविभागः। क्रियः क्यप् स्यात् इति प्रथमस्य सूत्रस्य अर्थः भवति। तेन कृत्या इत्यादयः इति सिद्ध्यति। शच चात् क्तिन् तेन क्रिया कृतिः इति उभयमपि सिद्ध्यति। सम्यक्। ततः इच्छा इति सूत्रं पठितम्। एतेन सूत्रेण इच्छा इति शब्दस्य निपातनं कृतं। तत्र उक्तम् इषेर्भावेशो यगभावश्च निपात्यते इच्छा। तत्र वार्तिकं पठितं परिचर्या परिसर्या मृगया टाट्यानामुपसङ्ख्यानम्। शः यक् च निपात्यते क्व परिचर्या इत्यत्र परिचर्या पूजा। ततः परिसर्या परिसरणम् अत्र गुणोऽपि निपात्यते। ततः मृगया इत्यत्र मृग अन्वेषणे चुरादोदन्तः भवति, अतः लोपाभावः अपि अत्र निपात्यते। शेयकी णिलोपः मृगया इति सिद्ध्यति। ततः अटतेः शेयकी इत्यशब्दस्य द्वित्वं, पूर्वभागे यकारनिवृत्तिर्दीर्घश्च अटाट्या इति च तत्र निपातितम्। ततः जागर्तेरकारो वा इति अग्रिमं तत्र वार्तिकं पठितं। अकारप्रत्ययः जागृ इति धातोः भवति। अतः पक्षे शः जागरा जागर्या इति रूपद्वयं पठितं। ततः अप्रत्ययात् इति सूत्रं पठितम्। अस्य सूत्रस्य अर्थः दृष्टः। प्रत्ययान्तेभ्यः धातुभ्यः स्त्रियाम् अकारप्रत्ययः स्यात्। चिकीर्षा पुत्रकाम्या इति रूपद्वयं सन्नन्तात् काम्यदन्ताच्च साधितं क्रमशः। ततः गुरोश्च हलः इति अग्रिमं सूत्रं पठितं। गुरुमतः हलन्तात् स्त्रियाम् अकारः स्यात् इति सूत्रस्य अर्थः दृष्टः। ईह ऊह इति रूपद्वयं साधितं। गुरोः किं भक्तिः, हलः किं नीतिः इति च पठितं। ततः निष्ठायां सेट् इति वक्तव्यम् इति वार्तिकं पठितम्। अतः तस्मात् आप्तिः इत्यत्र तत्र अकारप्रत्ययः न भवति इति। ततः गुरोः किं भक्तिः, हलः किं नीतिः इति किं तीतुत्रथ इति नेट् दीप्तिः नाम दीप्ति इत्यत्र इडागमः न भवति। तीतुत्रथ सर्वस्य निषेध्यते इति भावः। तत्रापि निषेधः उक्तः तीतुत्रेष्वग्रहादीनाम् इति वाच्यम् इति। अतः निगृहीतिः निपठितिः इति
रूपद्वयं तत्र साधितम्। अत्र तीतुत्रथः इति निषेधः न प्रवर्तते इति भावः। ततः षिद्भिदादिभ्योम् इति सूत्रं पठितं। षिद्भ्यः भिदादिभ्यश्च स्त्रियाम् अङ् स्यात् इति सूत्रस्य अर्थः दृष्टः। दृश ऋदृशोङ्योणः नाम षित्वस्य उदाहरणं, नाम षिदन्तस्य धातोः उदाहरणं जरा, भिदा। जरा इति एकं, भिदादिगणे पठितस्य भिदा इति। विदारणे एव अयं, भित्तिः तु अन्या। छिदाद्वैधिकरणे अन्यत्र छिद्दिः, चित्तिः, छिद्रं, चित्तिः अर्थात् छिद्रं। गुहा इति साधितं गिर्योषध्योः। अत्र गिरेः एकदेशः गिरिशब्देन विवक्षितः, अन्यत्र गूढिः। अन्यत्र आराहारा कारा तारा धारा, अत्र दीर्घत्वं निपात्यते, नाम गणे, भिदादिगणे एतेषु शब्देषु इति भावः। ततः आराशस्त्र्यमिति वक्तव्यम् इति गणसूत्रं पठितम्। आर्तिरन्या आङोर्तेश्चक्तिन् रेखा लेखा, अत्र गुणः चूडा। तथा धाराप्रपात इति वक्तव्यम् इति चापि गणसूत्रं दृष्टं। संख्यानिर्देशः तु न कृतः। ततः कृपेः सम्प्रसारणं च इति गणसूत्रं च पठितं। नाम कृपधातोः सम्प्रसारणमपि भवति, अप्रत्ययस्तु भवत्येव, अतः कृपा इति चापि तत्र रूपं सिद्धं भवति। इति इमानि सूत्राणि तत्र पठितानि। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। आराशस्त्र्यमिति वार्तिकं शस्त्रीप्रतोदः, तस्यामेव आरेत्यङन्तमित्यर्थः। आर् इति अङन्तमित्यर्थः। ननु ऋधातोः क्तिनि ऋतिरित्येव उचितं, न त्वार्तिरित्यत आह। आङोर्तेश्चेति आङ् पूर्वात् ऋधातोः क्तिनि उपसर्गाद्धृति धातौ इति वृद्धिरेकादेश इत्यर्थः। रेखा लेखेति गणसूत्रं। गुण इति लिखे रङि उपधः गुणः लकारस्य रेफश्चेत्यर्थः। चूडेति गणसूत्रं। धारा प्रपात इति वार्तिकम्। द्रव्यप्रपातने इत्यर्थः। कृपेः सम्प्रसारणं च इति गणसूत्रं। कृपधातुर्घटादौ अकारमध्यः। अत्र भाष्ये दृष्टानां गणसूत्रत्वं विज्ञेयम् इत्युक्तम्। सम्यक् इति एतावत्पर्यन्तः व्याख्यागतः भागः च अस्माभिः पठितः। अयम् अस्मत्क्रमे 12 पाठः उत्तरकृदन्तप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे उत्तरकृदन्तप्रकरणस्यास्य 13 पाठः आरब्धः भवति। तत्र इदानीम् अग्रिमं सूत्रं पठनीयं वर्तते। तत्र व्याख्याता मूले सूत्रं प्रति इङ्गितं करोति। चिन्ति पूजि मूले पश्यामश्चेत् तत्र सूत्रं दृश्यते। चिन्ति पूजि कथिकुम्भि चर्चश्च इति अस्ति। तत्र सूत्रस्य पदच्छेदं कुर्मः चेत् चिन्ति पूजि कथिकुम्भि चर्चः इति एकमेव पदं, नैव इति प्रथमं पदं। पञ्चमी विभक्तेः एकवचनान्तं भवति। समाहारद्वन्द्वः च अत्र वर्तते। च इति तु अव्ययपदं भवति। तत्र अङ् स्यात् इत्युक्तं वर्तते। नाम तत्र षिद्भिदादिभ्योम् इत्यतः अङ् इत्यनुवर्तते। भावे स्त्रियां धातोः प्रत्ययः परश्च एते च अनुवर्तन्ते। व्याख्याता कथयति एते चुरादयः, नाम ये धातवः तत्र पठिताः वर्तन्ते। चिन्त पूज कथ कुम्भ चर्च
चुरादिगणीयः तेभ्यः अथवा एतेभ्यः इति वक्तव्यं। ण्याससन्धः युच् इति प्राप्ते अङ् विधिः। ण्यासरन्धो युच् इति अग्रे पठिष्यते। तेन युच् प्राप्तः भवति ण्यन्तेभ्यः, परन्तु सः नापेक्षितः, अतः अङ् अत्र विधीयते। अतस् तोलयतेरपि सङ्ग्रहः इति। नाम अतः तोलयते, नाम तोलि इति धातोः अपि अत्र सङ्ग्रहः भवति, परन्तु सा चर्चा चात्तुला एवम् उक्तसमुच्चयार्थः। ततः पूर्वं प्राक्तनपङ्क्तिः न पठिता मया। किमुच्यमानमस्ति? चकारः अनुक्तसमुच्चयार्थः। अनुक्तस्यापि विषयस्य अन्तर्भावनाया चकारः पठितः वर्तते इति भावः। अतः तोलयतेरपि सङ्ग्रहः, नाम तोलयतिः अपि अत्र गृह्यते इति भावः। तदाह चात्तुलेति इति इत्यस्ति। तर्हि मूले किमुक्तम्? अङ् स्यात् युजोपपादः। अस्तु, तर्हि चिन्ति चिन्तधातोः णिच् केन? सत्यावकाशरूपमेण इत्यादिना, एवं खलु? तर्हि चिन्ति अस्मात् अङ् प्रत्ययः, चिन्ति आ, एवं खलु? णेरणिटि इत्यनेः लोपः भवति। चिन्त् आ, चिन्ता अदन्तलक्षणे टापि सति चिन्ता इति जायते। पूजी अस्मादपि तथैव, पूजी पूज णिच्, पूजी अङ् प्रत्ययः, णेरणिटि णेर्लोपः, पूजा अदन्तलक्षणे टापि सति पूजा। कथि कथा, अत्रापि तथैव। कुम्बी नाम ण्यन्तात् कुम्बी एतस्मात् इदित्वान्नुं भवति, यथा चिन्ति इत्यत्रापि इदित्वान्नुं जातः, अत्रापि अङ् णेर्लोपः अदन्तलक्षणे टापि सति कुम्बा। चर्चि चर्चपरिभाषणभर्त्सनयोः। कुम्बा इत्यत्र तु कुबि आच्छादने, कथा इत्यत्र कथवाक्यप्रबन्धे, पूजा इत्यत्र पूज पूजायां, चिन्ता इत्यत्र चितिस्मृत्याम्, इमानि एते धातवः अत्र भवन्ति। अस्तु, चर्चा इत्यत्र किमुक्तं? चर्चपरिभाषणभर्त्सनयोः। तर्हि चर्च इत्येतस्मात् णिच् ण्यन्तात् अङ् णेर्लोपः अदन्तलक्षणे टापि सति चर्चा इति सिद्ध्यति। चात्तुला व्याख्या तदाह चात्तुलेति मूले उक्तं खलु, मूले कोष्ठके सः पाठः दृश्यते। अतः तुल इति धातुः भवति उन्मानार्थकः, ततः णिचि तत्र तुलि इति भवति। वस्तुतः लघुपदगुणः स्यात्, परन्तु लघुपदगुणः न भवति अत्र। परन्तु सः लघुपदगुणः युक्त्या वार्यते। तत्र सूत्रमस्ति तुल्यार्थैरतुलोपमाभ्यां तृतीयान्यदरस्यां। तत् तुल्यार्थै अतुलोपमा, तत्र तुल इति शब्दः प्रयुक्तः, तत्रापि लघुपदगुणः न दृश्यते। अतः तत्र निपातनवशात् अथवा तन्निर्देशवशात् प्रकृते लघुपदगुणः न भवति। अतः तुलि अङ् णेरणिटि तुल अ टाप् तुला इति सिद्ध्यति। सम्यक् इति अयं विशेषः अत्र भवति। अग्रिमं सूत्रम् अधुना पठामः। आतश्चोपसर्गे इति अस्ति। आतः इति पञ्चम्यन्तम्, उपसर्गे इति सप्तम्यन्तम्। स्त्रियाम् इत्यनुवर्तते, स्त्रियाङ्क्तिन् इत्यतः भावे इति आयाति। अकर्तृचकारके संज्ञायाम् इत्यतः अकर्तृचकारके, अपि च षिद्भ्यदादिभ्योङ् इत्यतः अङ् धातोः प्रत्ययः परश्च, एतच्च सर्वम् अनुवर्तते। अङ् स्यादिति मूले उक्तं खलु, अङ् स्यात् कथयति सूत्रार्थम्। उपसर्गे उपपदे आदन्तात् धातोः अङ् स्यात् भावे अकर्तरिचकारके इत्यर्थः इति कथयति व्याख्यातः सूत्रार्थं सम्यक्तया। सम्यक्
क्तिनोपवादः क्तिनः अयम् अपवादः वर्तते। प्रदेति मूलस्य प्रदा प्रपूर्वकात् दा धातोः आतो लोप इति च इति आल्लोपः खलु। तर्हि प्रदा आलोपः प्राद् अ प्रदा अदन्तलक्षणेटापि पुनः प्रदा इत्येव सिद्ध्यति। उपदा व्याख्यातः एवम् उपदा इत्यपि। तर्हि उपपूर्वकात् दा धातोः तदेव आतो लोप इति च अदन्तलक्षणेटापि उपदा इति सिद्ध्यति। एवं खलु। ततः अग्रे गते ननु षदि षदित्यत्र कथं पाठः भ्रष्टो वा। षदिति अस्ति ननु षदिति अन्तरिति च अव्ययपूर्वाद्धायः कथमं यतः श्रद्धा इति साधनीयम् अन्तर्धा इति चापि साधनीयम्। तयोः उपसर्गत्वाभावादित्यत आह श्रदन्तोरुपसर्गवत् वृत्तिरिति। तत्र वार्तिकमस्ति। श्रदन्तरोः श्रदन्तो मूले पठन्तु पश्यन्तु श्रदन्तरोरुपसर्गवद्वृत्तिः इति। कोऽर्थः कथयति षट्शब्दस्य अङ्विधौ उपसर्गत्वं वाच्यम् इति अन्तःशब्दस्याङ्किविधिणत्वेषु उपसर्गत्वं वाच्यम् इति च वार्तिकात् तयोः उपसर्गत्वात् तत्पूर्वकात् आदन्तात् धातोः अङ् प्रत्ययात्मक कृत्यप्रत्ययरूपा वृत्तिरित्यर्थः इति। नाम वार्तिकेन एतेन तत्र उपसर्गत्वं प्रतिपाद्यते। वस्तुतः मूले यद्वार्तिकम् उक्तम् अस्ति तद् भाष्ये पठितस्य वार्तिकद्वयस्य लाघवेन कथनं वर्तते इति। सम्यक्। अग्रे गते वृत्तिर्व्याख्यातः वृत्तिरिति णत्वस्याप्युपलक्षणं तेन अन्तर्धः अन्तर्धीः अन्तर्णयति इत्यादि इति दिक् इति। अस्तु। तर्हि किं तर्हि रूपसिद्धिः जाता खलु। षत् इति पूर्वपदात् उपसर्गभूतात् नाम उपसर्गत्वम् अत्र अतिदिष्टं वर्तते। धा धातोः अङ् भवति आलोपः अनन्तलक्षणटापि च सति श्रद्धा इति भवति। षत् इति च श्रद्धार्थे प्रयुज्यमानम् अव्ययं भवति। अन्तर्धा इति अस्ति। अन्तर्पूर्वकात् धा इति धातोः अङ् भवति आतोलोपेटि च ततः अदन्तलक्षणेटापि सति अन्तर्धा इति सिद्ध्यति इति अस्ति। स्त्रीलिङ्गे एते सर्वेपि शब्दाः साधिताः वर्तन्ते अत्र। उपसर्गे घोः किः इत्यनेन किः अन्तर्धिः इति। तच्च पुल्लिङ्गे किप्रत्ययः अपि भवति इति भावः। यतः घुसंज्ञकः अयं वर्तते। ततः परन्तु अन्तर्धा अन्तर्धिः इत्यत्र बाध्यबाधकभावः तु नास्ति प्रायः। आतश्चोपसर्गे इति अङ् अस्ति उपसर्गे घोः किः इति किः वर्तते। तर्हि रूपद्वयमपि यत्र साधितम्। अस्य विश्लेषणं व्याख्यात्रा तु न कृतम्। एवं खलु। न च तत्त्वबोधिन्यां किमप्युक्तं दृश्यते। तृतीयपादे 92तमं सूत्रं भवति उपसर्गे घोः किः इति। इदं तु षडुत्तरशततमं सूत्रं वर्तते। स्त्र्यधिकारे वर्तते परन्तु एकस्मिन्नेव अधिकारे उभौ अपि न स्तः खलु। यदि एकस्मिन्नेव अधिकारे उभौ अपि भवतः तदा वासरूपविधेः प्रवृत्तिः स्यात्। वासरूपविधिना च किमुच्यते
अस्मिन् धात्वधिकारे असरूपः प्रत्ययः वा विकल्पेन बाधकः भवति। तर्हि अङ्कि अनयोः रूपभेदः वर्तते, तथापि सा परिभाषा नाम तस्याः परिभाषायाः अत्र प्रवृत्तिः न भवति इति न। कुतः? यतः स्त्रियाम् इति अधिकारे विधिद्वयं नास्ति। एकः स्त्रियाम् इत्यतः बहिः अस्ति किः, अपरः स्त्रियाम् इत्यत्र अस्ति। यदि उभावपि अत्र अभविष्यतां तदा सा परिभाषा अत्र न प्रवर्तते इति वक्तुं शक्यते स्म। अतः पर्यायेण उभयोः अपि प्रवृत्तिः भवितुमर्हति इति अस्माभिः स्वमेधया अत्र विचारणीयं। पूर्वमेतादृशाः विचाराः जाताः वर्तन्ते इति अत्र विशेषः भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। व्याख्याता इङ्गितं करोति न्यास इति। मूले पश्यामश्चेत् न्याससन्धो युच् इत्यस्ति। तत्र न्याससन्धः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। णिश्च आश्च सन्थ च युच् इति प्रथमान्तं भवति। न्याससन्धः इत्यत्र समाहारः भवति। सम्यक्। तत्र कथयति णि आस सन्ध एभ्यः स्त्रियां भावादिषु युच् स्यादित्यर्थः। एवं खलु। तर्हि आम्, उदाहरणं द्रष्टव्यं। मूले कथयति अकारस्यापवादः। अकारप्रत्ययः प्राप्तः भवति अप्रत्ययात्, एवं खलु। तस्य अयम् अपवादः भवति। व्याख्याता कथयति तदपि अप्रत्ययात् इति विहितस्य इत्यर्थः। यत् णिच् विधीयते यदि, तर्हि णिच् धातोरेव खलु विधीयते। धातोश्चेद् विधीयते तर्हि सः प्रत्ययः, सः धातुः प्रत्ययान्तः जायते। ततः पुनः स्त्रियाम् अङ् इति प्रत्ययः भवति। न वा? अस्तु, रूपं साधयामः। कारण इत्यस्ति। प्रकृते कारण इत्यत्र कृधातोः णिच् भवति। अचञ्यणित् इत्यनेन वृद्धिर्जायते, रपरस्सति सा प्रवर्तते, कारी इति जायते। ततः ण्यन्तात् अस्मात् युच् भवति। कारी युच् अनादेशः। कारी अन अणेर्णिट् इति अणेर्लोपः। कार अन कारण अणत्वं कारण अदन्तलक्षणेटापि कारणः इति सिद्ध्यति। हृधातोः एवमेव साक्षात् हारण। हृणिच् हारणिच् हारि हारि यु हारि अन अणेर्णिटि हार अन हारन अणत्वं हारण अदन्तलक्षणेटापि हारण इति सिद्ध्यति। ण्यर्थः अत्र वर्तते सर्वत्र। ततः अग्रे वार्तिकम् अत्र पठ्यते, परन्तु ततः पूर्वम् आसना इत्यपि अस्ति खलु। आसधातोः ण्यन्तात् आसना इति सिद्ध्यति। पुनः न्याससन्धो युच्। सन्ध इत्यपि अस्ति खलु धातुः पठितः। शथि इत्येतस्य द्वित्वान्नं भवति। अतः सन्ध णिच् सन्धि युचि सन्धना इति सिद्ध्यति। एवं खलु। ततः अत्र वार्तिकं पठ्यते। व्याख्याता इङ्गितं करोति घट्टिवन्दी इति। मूले पश्यन्तु, घट्टिवन्दिविधिभ्यश्चेति वाच्यम् इत्यस्ति। अण्यन्तत्वात् युचो विधिः इत्युच्यते। एते अण्यन्ताः न सन्ति इति कृत्वापि, अथवा णिच् एतैः यदा हेतुमण्णिजपि यदि अस्ति, हेतुमण्णिच यदि अत्र न विवक्षितः,
तदापि अत्र युच् भवतु एतदर्थं परिगणना। घट्टना एवं खलु, घट्टचलने इति धातोः अणिचि, घट्टि नैव नैव णिचः प्रसङ्गः, घट्टचलने इति धातोः युच् अनादेशः, स्त्रियां टाप् घट्टना। वन्दधातुः वर्तते, वदि अभिवादनस्तुत्योः इति धातुः भवति, इदित्वान्नं भवति, वन्द युच् वन्दना प्रसिद्धः प्रयोगः। यु अनादेशः अदन्तलक्षणं टाप् इति भावः। वेदना विद्लुद् लाभे इति धातुः भवति, वेदने इति कथयति, लाभार्थात् विचेः युच् व्याख्यानात्, विदेः युच् लाभार्थकः एव स्वीक्रियते इति व्याख्यानबलात्, अतः वेदना इति सिद्ध्यति, अनादेशः टाप् च। कथयति विदज्ञाने इत्यस्य तु वित्तिः, वेदज्ञानानिवासेषु विदवेदनाज्ञाननिवासेषु इति चुरादेस्तु न्याससन्त इति युचि वेदनेत्यपि, एवं खलु इति एतद्वार्तिकगतः विशेषः वर्तते। इतोपि अत्र वार्तिकद्वयम् अस्ति, अग्रिमं वार्तिकमस्ति इषेरनिच्छार्थस्य इति अस्ति। नाम तत्र इषधातुः यदि इच्छार्थेन प्रयुक्तः भवति तदा अस्मादपि युज् भवति, युज् वक्तव्यति शेषः। कोऽर्थः? अन्वेषण इति, मार्गण इत्यर्थः। तर्हि अत्र अनु इति उपसर्गपूर्वकात् इच्छार्थः न भवति, अन्वेषणार्थः गम्यते। तर्हि अनु इष् अन्विष् युच् धातोः गुणः अन्वेष अनादेशः अन अणत्वम् अन्वेषण अदन्तलक्षणेटापि अन्वेषण इति सिद्ध्यति। इच्छायां तु अन्विष्टिः इति भवति। सम्यक्। अग्रे वार्तिकं भवति, अन्विष्टिः नाम क्तिन् प्रत्ययः अस्ति तत्र इति, व्रश्च इत्यादिकं षत्वं समर्थव्यं, ष्टुत्वम् अपि विधेयम्। परेर्वा इत्यस्ति, परेः पञ्चम्यन्तं भवति। इषेरनिच्छार्थस्य इत्यतः इषेः इत्यनुवर्तते। तदेव व्याख्याता कथयति परेर्वेति, परिपूर्वकात् इषेर्युज्वेति इत्यर्थः, विकल्पेन युज् भवति इति भावः। एकस्मिन् पक्षे युज्, अपरस्मिन् पक्षे क्तिन्। पर्येषण इति, अपि च परीष्टिः, परीष्टिः इति व्रश्चवर्षिति शः, तदुक्तमेव खलु इति रूपद्वयम् अत्र भवति। कोऽर्थः? पर्येषण परिचर्या इत्यपि अर्थः दृश्यते कोशे। अस्तु, इदानीम् अग्रिमं सूत्रं पठनीयं वर्तते। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, रोगाख्यायाम् इत्युक्त्वा। मूले यदि पश्यामः तर्हि तत्र सूत्रं दृश्यते, रोगाख्यायां मुल्बहुलम् इति। स्त्रियामित्येव इति व्याख्याता कथयति, नाम अनुवर्तते इति भावः। तत्र रोगस्य आख्या रोगाख्या, तस्यां रोगाख्यायाम् उणुल् इति प्रथमान्तं, बहुलम् इति चापि प्रथमान्तं भवति। तत्र नाम सूत्रस्य अर्थः द्रष्टव्यः आदौ तु। नाम रोगाख्या गम्यमाना यदि भवति तदा भावे स्त्रियां, स्त्रीत्वविशिष्टे भावे कर्तृभिन्ने च कारके, नाम अकर्तृ च कारके तत्सर्वम् अनुवर्तते, बहुलम् उण् इति प्रत्ययः भवति इति सूत्रस्य अर्थः। अतः
अकर्तृचकारके संज्ञायाम् इत्यतः कर्तृचकारके भावे इति च अनुवर्तते। धातोः प्रत्ययः परश्च इति स्त्रियाम् इति च अधिकारः तु अस्ति एव। अग्रे कथयति प्रच्छर्दिकेत्यस्य विवरणं मूले उदाहृतं किल प्रच्छर्दिका कोऽर्थः वमिः अर्थात् वमनं। तर्हि अत्र छृदीसन्दीपने इति भवति। व्याख्याता कथयति वमनमित्यर्थः। अस्तु, तर्हि प्र ऊसरपूर्वकात् सन्दीपने प्रच्छृद् इति भवति, णुल् भवति, रोगाख्यायां णुल् बहुलम् इत्यनेन तस्य अकादेशः एवं खलु। तर्हि प्रच्छृद् अक पुगन्तलघुपदस्य इत्यनेन लघुपदगुणः प्रच्छर्द् अक छे च इति छकारात् पूर्वं टुक् अपि भवति, तस्य श्चुत्वं भवति। प्रच्छर्दक प्रत्ययस्थानकात् पूर्वस्य आदिदाप्यसूपः एवं खलु, टापि परतः इत्वं भवति। प्रच्छर्दिका इति सिद्धं भवति। सम्यक्। रोगः सः वमनं कश्चन रोगः भवति। ततः प्रवाहिकेत्यस्य विवरणं ग्रहणीति अतिसारविशेषः रोगविशेषः एव प्रवाहिका। तर्हि प्र ऊसरपूर्वकात् वः प्रापणे इति धातोः रोगाख्यायां णुल् बहुलम् इत्यनेन णुल् भवति, तस्य अकादेशः। अत उपधायाः इत्यनेन उपधः वृद्धिः भवति। प्रवाह अक प्रवाहक टापि परतः प्रत्ययस्थानकात् पूर्वस्य आदिदाप्यसूपः इत्यनेन इत्थं भवति। प्रवाहिका इति सिद्ध्यति। सम्यक्। ततः विचर्चिका व्याख्याता कथयति विचर्चिका इत्यस्य विवरणं पाम इति। अयमपि कश्चन रोगविशेषः वर्तते। तर्हि वि उपसर्गपूर्वकात् चर्चपरिभाषणभर्त्सनयोः चर्च एतस्मात् णुल् अकादेशः विचर्च अक विचर्चक प्रत्ययस्थात् कात् इत्यादिना इत्वं विचर्चिका आ विचर्चिका इति सिद्ध्यति। कोऽर्थः पामा नाम कीदृशः रोगः एषः? चर्मरोगविशेषः एव कश्चन अयं भवति। अर्थान्तरं तु द्रष्टव्यं, नाम कश्चन भिन्नरोगाय अपि कस्मैचित् भिन्नरोगाय अपि अयं शब्दः प्रयुज्यते वा इति तु द्रष्टव्यं। सम्यक्। क्वचिन्न इति मूले क्वचिन्न अर्ध इति धातुः व्याख्याता कथयति णुल् इति शेषः बहुलग्रहणादिति भावः अर्धेति अर्तिशब्दस्य अर्धहिंसायामिति प्रकृतिदर्शनमिदम् अर्ध इति शिरोर्तिरिति शिरोर्तिः शिरः पीडा इत्यर्थः एवं खलु। अर्धेः क्तिन् अर्ध ति ति तु त्रतः शिशुसर्गशीर्षिति नेटनम् इडागमः न भवति। अतः दकारः रणधातोः दकारः तस्य खरिज इति चर्तव्येन तकारः भवति अर्तिः शिरोर्तिः नाम शिरोवेदना शिरः पीडा इत्यर्थः। इति सूत्रे विशेषो भवति। इदानीं वार्तिकमस्ति अत्र। तत्र धात्वर्थनिर्देशेण णुल् वक्तव्यः इत्यस्ति। धातोः अर्थनिर्देशः यदि कर्तव्यः तदा णुल् वक्तव्यः इति। एवं खलु। व्याख्याता कथयति धात्वर्थे निर्देष्टव्ये धातोः स्वार्थे णुल् बहुलम् इत्यर्थः स्त्रियामेव एवं खलु। आसिका शायिका इदानीं यथा आसिका इति अस्ति आसु उपवेशनार्थः भवति खलु तस्य, अतः तस्य एव अर्थस्य कथनाय प्रकृते णुल् भवति इति एवं खलु। आसनं शयनम् इत्यर्थः पश्यन्तु वानव धातोः अर्थकथनाय अपि केवलं णुल् भवति।
धात्वर्थनिर्देशे णुल् वक्तव्यः इति। तर्हि आसिका इत्यत्र तदेव आसधातोः णुल् अकादेशः आसक प्रत्ययस्थापकात् इति इत्थम् आसिका इति सिद्ध्यति। एवं खलु। शायिका शी धातोः णुल् वृद्धिः भवति शै अकादेशः भवति खलु णुल् योरनाकौ इति न विस्मर्तव्यम्। अतः ततः च आयादेशः शाय अक शायक प्रत्ययस्थापकात् इति इत्थं शायिका शायिका इति सिद्ध्यति। अग्रे अत्र वार्तिकमस्ति इक्ष्तिपौ धातुनिर्देशे भेदः अस्ति। पूर्वं धात्वर्थस्य निर्देशे णुल् उक्तः, अधुना तु केवलस्य धातोः निर्देशः कर्तव्यः चेत् इक् अपि च ष्टिप् इत्येतौ प्रत्ययौ भवतः इति भावः। इक् च ष्टिप् च इक्ष्टिपौ धातोः निर्देशः धातुनिर्देशः। अयं च विषयः अस्माकं न नूतनः, वयं ग्रन्थारम्भादेव एतत् चर्चयन्तः स्मः। व्याख्याता कथयति धातुस्वरूपे निर्देष्टव्ये इक्ष्तिपौ वक्तव्यौ इत्यर्थः। धातुस्वरूपमेव वाच्यम् इति फलितम् एवं खलु। तर्हि मूले पाचः इति जातं, तर्हि इकारः स्थापनीयः पचिः। तर्हि पचिः पचतिरित्यर्थः। कोऽर्थः? पचधातुरित्यर्थः। पचिः नाम पचधातोः इक् पचि कृतप्रत्ययः अयम्, अतः अस्य प्रातिपदिकत्वं सम्बध्यते कृतद्धितसमासाश्च इत्यनेन। पचतिः एवं खलु। अत्र ष्टिप् प्रत्ययः वर्तते। ष्टिपि शितिष्टिपि परतः अत्र शबपि भवति, अतः कर्तृशप् इत्यनेन पचतिः इति। व्याख्याता कथयति शित्वेन सार्वधातुकात् छप्। आमाम् अस्तु। अग्रे अकर्तृकवाचकत्वे अपि उपसर्गात् सुनोति सुवति इति निर्देशात् शबादिविकरणाः। अयमस्ति विषयः। कर्तृर्थे सार्वधातुके परतः इति खलु उच्यते। तर्हि अत्र यः विहितः वर्तते ष्टिपु अथवा यः इक्, सः तु कर्तृर्थे नास्ति खलु, सः तु धातुनिर्देशार्थे वर्तते खलु। तथापि उपसर्गात् सुनोति सुवति इति निर्देशात् शबादिविकरणाः भवन्ति। नाम सुनोति ष्टिपानिर्देशः अस्ति तत्र, तथापि श्नु इति विकरणः दृश्यते। ष्टिपि परतः इति भावः, अतः विकरणाः ष्टिपि परतः भवन्ति इति भावः। शित्वसामर्थ्यात् इति तु प्राञ्चः इति प्राचीनवैयाकरणेन उक्तं वर्तते। कथयति तन्न कुतः पिबतिः गायतिरित्यादौ पिबाद्यादेशप्रवृत्त्या आत्वनिवृत्त्या च शित्वस्य चरितार्थत्वादित्यलम्। एवं खलु। अतः शित्वस्य भिन्नं प्रयोजनमस्ति भोः। अतः उपसर्गात् सुनोति इत्यादिषु विकरणसहितस्य निर्देशः कृतः वर्तते इति कृत्वा तज्ज्ञापकं भवति यत् प्रकृते अकर्तृर्थे परतः अपि अकर्तृत्ववाचकत्वे सत्यपि प्रत्ययस्य विकरणाः भवन्ति। आचार्यस्य व्यवहारेण तज्ज्ञायते। कथयति अत्र स्त्रियाम् इति न सम्बध्यते व्याख्यानात्। ओह् तथा अस्ति। त्रिपुल्लिङ्गे एव एते निर्देशाः भवन्ति, स्त्रियाम् इति तु अत्र सम्बद्धं न भवति। समीचीनम्। ततः अग्रे वार्तिकम् अस्ति पुनः। अत्र विशेषाः वार्तिकगताः सन्ति, नाम विशेषाः वार्तिकैः एतैः उच्यमानाः सन्ति, ते ज्ञेयाः। वार्तिकमस्ति वर्णात्कारः इति इत्यस्ति। कोऽर्थः? व्याख्यातादौ कथयति वार्तिकं वर्णात् इति पञ्चम्यन्तं, कारः इति च प्रथमान्तं भवति। एवं खलु।
ततः निर्देश इत्येव इति निर्देश इति नाम अनुवर्तते नाम वर्णस्य निर्देशः यदि कर्तव्यः तर्हि वर्णस्य निर्देशे कर्तव्ये अपि निर्देशे कर्तव्ये कार इति प्रत्ययः भवति इति भावः। व्याख्याता कथयति अ इ उ इत्यादि वर्णनिर्देशे कर्तव्ये वर्णानुकरणात् अ इ उ इत्यादि प्रातिपदिकात् स्वार्थे कारप्रत्ययः स्यादित्यर्थः। अकारः इति उदाहरणम् अवर्णः इत्यर्थः। सम्यक् कथयति इह कारप्रत्ययस्य धातोः अविहितत्वे अपि अधिकारबलात् कृत् संज्ञा एवं खलु। अतः कृतसंज्ञक एव अस्ति अयमपि कारप्रत्ययः, अत एव प्रातिपदिकत्वं सम्पद्यते खलु। अधिकारे मध्ये आगत्य पठितः अयं प्रत्ययः धातोः न विधीयमानः वर्तते, तथापि कृतसंज्ञा अस्य भवत्येव इति भावः। अतः प्रातिपदिकत्वात् सुबुत्पत्तिः इति भावः। कथयति ककारस्य नेतसंज्ञा प्रयोजनाभावः। अकार इति प्रत्ययः खलु, ककारस्य इति संज्ञा लषक्व तद्धित इत्यनेन भवतु इति चेत् न भवति। कुतः? प्रयोजनाभावात्। कथयति अनार्धधातुकतया आकार इत्यादौ आतो लोप अप्रसक्तेः एवं खलु। न आर्धधातुकत्वम् अस्य नास्ति। तिंशित् सार्वधातुकम् आर्धधातुकं शेषः एवं खलु। नाम अयम् आकार तत्र आ इति एतस्मात् परतः कार इति अस्ति खलु, आतो लोपीडिज इति भवेत् खलु लोपः। आ इति लुप्तश्चेत् तर्हि तु कार इत्येव भवति खलु। तर्हि कथयति इत्यादौ आतो लोप अप्रसक्तेः नाम आर्धधातुकत्वमस्य नास्ति, नाम धातोः न विहितः अयम् इति कृत्वा वा न वा। अतः आर्धधातुकत्वमस्य नास्ति इति कृत्वा आतोलोपिडिज इत्येतस्यापि अत्र प्रवृत्तिः न भवति, लोपस्य अप्रसक्तिः नाम लोपः न भवति। अनार्धधातुकत्वादेव नेट् नाम आर्धधातुकत्वमस्य नास्ति इति कृत्वा इडागमोऽपि न भवति। कथयति बहुलग्रहणानुवृत्तेः क्वचिन्न अस्यच्छौ इत्यादौ एवं खलु। नाम रोगाख्यायां नुल्बहुलम् अत्रैव खलु पठ्यते तत् सर्वम्। अतः बहुलमिति अनुवर्तते, अतः क्वचिन्नापि भवति, अतः अस्य इत्यपि वदामः एवं खलु इत्यस्ति। ततः अग्रे ककार इति मूले उक्तं खलु, ककारः कवर्णः इत्यर्थः एवं खलु। कथयति प्रकृतौ अकारः उच्चारणार्थः। प्रकृतौ एवमेव क इति अस्ति खलु, तत्र अकारः यः भवति सः उच्चारणार्थः वर्तते। वस्तुतः अत्र विवक्षितः तु क इत्येव। कथयति न पुनः अन्तरेण अचं व्यञ्जनस्य उच्चारणं भवति, नाम अचं विना व्यञ्जनस्य उच्चारणमेव न सम्भवति इति उच्चैरुदात्तः इति सूत्रभाष्यात् एवं खलु। इति सूत्रभाष्ये उक्तं वर्तते। यत्किमपि व्यञ्जनं यदस्ति तद् स्वरं विना उच्चारयितुमेव न शक्यते भोः एवं खलु। क्वचित् सङ्घातादपि कप्रत्ययः इत्यवस्थिते। अयं विषयः मूले नोक्तः, परन्तु भवति यथा एवकारः इत्यादौ वषट्कारः इति सूत्रनिर्देशात् एवं खलु। सूत्रमस्ति खलु उच्चैस्तरां वा वषट्कारः इति एवं खलु। अतः सङ्घातादपि भवति, नाम वर्णसङ्घातादपि भवति। एवकारः वषट्कारः कथयति सर्वे चकाराः प्रत्याख्यायन्ते इति भाष्य एवमेव सर्वे चकाराः प्रत्याख्यायन्ते
इति भाष्याच्च। तर्हि च इत्यत्र तु अकारः उच्चारणार्थः नास्ति खलु, भाष्ये प्रयोगः कृतः वर्तते। सर्वे चकाराः प्रत्याख्यायन्ते वा न वा। तर्हि च इति व्यञ्जनं विवक्षितं चेत् तदा तु अस्तु, आं तत्र अकारः उच्चारणार्थः वर्तते। परन्तु चार्थे द्वन्द्वः अथवा अन्यत्र वा यत्र च इति पठितं वर्तते अव्ययत्वेन, अव्ययपरके शब्दे च इत्येतस्मिन् तु यः अकारः वर्तते सः अकारः उच्चारणार्थकः नास्ति, यतः स्वररहितं च इति अव्ययं नास्ति एव। अतः तत्र चकाराकारसङ्घात् रूपात् च इति शब्दात् कारप्रत्ययः भाष्ये दृश्यते। अतः एवं भाष्याच्च तत्र सङ्घातादपि क्वचित् भवति इति अवगन्तव्यं। नाम शुद्धात् वर्णादेव तु भवत्येव, परन्तु तस्मादेव भवति, सङ्घात् रूपात् वर्णान् न भवति इति नास्ति। एवं खलु इति अस्ति अत्र विशेषः। अग्रे पुनः वार्तिकमस्ति, रादिफः इत्यस्ति। एवं खलु, तत्र रात् इति पञ्चम्यन्तं भवति, इफः इति प्रथमान्तं भवति। व्याख्याता कथयति वाच्यति शेषः, अग्रे च कथयति वासरूपविधिना कारप्रत्ययोऽपि कथयति। अत्र स्त्रियाम् इत्यस्य अनुवृत्तेः अनभ्युपगमेन अस्त्रियामिति निषेधाभावात्। कोऽर्थः? किं भोः, वासरूपविधेः स्त्रियामित्यधिकारे प्रवृत्तिर्न भवति खलु। अतः वासरूपविधिः कथं प्रवर्तते? अतः प्रकृते इफ इत्येव स्यात् खलु प्रत्ययः, कार् इति न स्यात् खलु, तेन रेफः इत्येव प्रयोगः स्यात् खलु, रकारः इति प्रयोगः न स्यात् खलु इत्युच्यते। इति चेत् तथा न, प्रकृते स्त्रियामिति न सम्बध्यते। तदेव कथयति खलु वासरूपविधिना कारप्रत्यये अत्र स्त्रियाम् इत्यस्य अनुवृत्तेः अनभ्युपगमेन, नाम येषु वार्तिकेषु स्त्रियामिति न सम्बध्यते, तस्य अनुवर्तनमत्र नास्ति व्याख्यानात्। अस्त्रियामिति निषेधः भावः, नाम अस्त्रियामिति निषेधः अत्र न प्रवर्तते। कः सः निषेधः, क्व च अस्ति? वासरूपः अस्त्रियाम् इति सः निषेधः वर्तते। एवं किल। अतः रेफः इत्यपि भवति, रकारः इत्यपि भवति। तत्त्वबोधिन्यामपि इदमस्ति वासरूपविधिना कारोऽपि तेन रकारादीनि नामानि शृण्वतो मम पार्वती इत्यादिप्रयोगः साधुरेव इत्युच्यते। इति पुराणप्रयोगः साधितः वर्तते तत्र तत्त्वबोधिन्यां। सम्यक् इत्यस्ति। भाष्ये रकारः इति अस्ति वा इति तु द्रष्टव्यं, रकारप्रयोगः। अथवा इदं सर्वमपि व्याख्यानं भाष्ये अस्ति वा इति तु द्रष्टव्यं। वस्तुतः अहं भाष्यम् अधुना पठन् अस्मि। तत्र इक्ष्तिपौ धातुनिर्देशे इति उक्त्वा वर्णात्कारः इत्युक्तं, वर्णात्कारप्रत्ययः वक्तव्यः, अकारः इत्युक्तं, ततः रादिफो वक्तव्यः, रेफः इति अस्ति। तदनन्तरम् अयं विचारः यः तत्त्वबोधिन्याम् अथवा बालमनोरमायां दृश्यते सः भाष्ये नास्ति, प्रकृते कौमुद्यां मूले अपि नास्ति वस्तुतः। अतः अनयोः व्याख्यात्रोः इदं व्याख्यानं तु चिन्त्यं प्रौढमनोरमायां कृतवान् स्यात् वा न वा इति द्रष्टव्यं। रकारादीनीति प्रयोगः यः पुराणप्रयोगः दृश्यते तस्य तु प्रकारान्तरेण सिद्धिः कथञ्चित् वक्तव्या बहुलग्रहणसामर्थ्यात् वा इति। मुनित्रयस्य क्वचित् रकार इति प्रयोगः अस्ति वा इति तु द्रष्टव्यमस्ति। सम्यक्। अपि च वासरूपविधिः नाम तस्य अनुवर्तनमत्र न सम्बध्यते इति यदुक्तम्, अस्तु न सम्बध्यते सत्यं, परन्तु तादृशव्याख्याने मानं किं, पुराणप्रयोगमादाय भवन्तः कुर्वन्ति इति, परन्तु कारप्रत्ययो विपक्षे भवति इति
तत्र शिष्टप्रयोगः विशिष्य तत्र अस्माकं मुनित्रयप्रयोगः कश्चन अस्ति वा इति मृग्यम् अस्ति। अतएव अत्र विद्वत्सु मतभेदाः वर्तन्ते। केचन रेफः इत्येव साधुः इति कथयन्ति, केचन एवं युक्त्या रकारः इत्यपि साधुः इत्यपि अभिप्रयन्ति। भवतु। अग्रे पुनः अत्र वार्तिकम् अस्ति, वार्तिकं पश्यामः। मत्वर्थाच्छः इत्यस्ति। तत्र व्याख्याता कथयति वार्तिकार्थं मत्वर्थशब्दात्, मत्वर्थात् इति पञ्चम्यन्तं भवति। मतुः अर्थः यस्य सः मत्वर्थः, तस्मात् मत्वर्थात्। मत्वर्थशब्दात् स्वार्थे च प्रत्ययः वाच्यः इत्यर्थः। एवं खलु? तर्हि मत्वर्थ छ वस्तु मत्वर्थः नाम अत्र शब्दस्वरूपं ग्राह्यं सम्यक्। मत्वर्थे विहितः कश्चन प्रत्ययो वा तदन्तो वा सः न ग्राह्यः, शब्दस्वरूपं। यतः लक्ष्यं किमस्ति? मत्वर्थीयः इति। अस्तु, तर्हि कथयति ननु मत्वर्थीय इत्यत्र कथं यस्येति अकारलोपः कुतः? अतद्धितपरत्वात् अभत्वात् चेति इत्यतः। मत्वर्थ इति शब्दात् छ प्रत्ययः विधीयते, सोऽयं छ प्रत्ययस्तु तद्धितप्रत्ययः नास्ति खलु। तथा चेत् मत्वर्थ इत्यर्थकारोत्तरवर्तीयः ईकारः वर्तते, क्षन्तव्यः अकारः वर्तते, तस्य लोपः न स्यात् खलु यस्य इत्यनेन। तथा चेत् गुणः स्यात्। मत्वर्थ ईय छस्थाने ई आदेशः भवति, आयने ईयः फडखजकां प्रत्ययादिनाम् इत्यनेन। तर्हि मत्वर्थ ईय गुणे सति मत्वर्थेय इति स्यात्, तथा तु न भवति खलु। अतः कथयति बहुलवचनादकारलोप इति। एवं खलु? बहुलवचनात् नाम रोगाख्यायां नृणु बहुलम् इत्यतः बहुल यतः तत्रैव एतानि सर्वाणि वार्तिकानि पठितानि सन्ति, ततः बहुलग्रहणसामर्थ्यात् अकारलोपः भवति, मत्वर्थीयः इति सिद्ध्यति। तदेव अग्रे कथयति मत्वर्थः यस्य प्रत्ययस्य सः मत्वर्थः प्रत्ययः इति भावः। स एव मत्वर्थीयः, सः मत्वर्थः, स एव मत्वर्थः, नाम स्वार्थे अञ्च प्रत्ययः वर्तते इति भावः। तसौ मत्वर्थे इत्यत्र तु बहुलग्रहणान् न, अत्र तु छ प्रत्ययः बहुलग्रहणान् न भवति। अतः मत्वर्थे प्रत्यये परतः इत्यपि प्रयोक्तुं शक्यते, अतः मत्वर्थे इत्यपि प्रयोक्तुं शक्यते, मत्वर्थीयः इत्यपि प्रयोक्तुं शक्यते इति भावः। कथयति शैशिकान् मतुवर्थीयात्, शैशिको मतुवर्थीयः नेष्टः इत्युक्तं खलु पूर्वम्। इत्यत्र भवार्थे गहादिभ्यात् छः बोध्यः, शैशिकात् मतुवर्थीयात्। तत्र तु भवार्थ नाम तत्र भवः नाम मतुवर्थे भवः इत्येतस्मिन् अर्थे गहादिभ्यश्च इत्यनेन छ प्रत्ययः बोध्यः नाम तस्यां कारिकायां यः प्रयोगः कृतः वर्तते तस्य प्रयोगस्य एवं प्रकारान्तरेण सिद्धिः उच्यमाना वर्तते इति भावः। सम्यक् इति एतावान् विशेषः अस्मिन् वार्तिके भवति। अग्रिमं वार्तिकम् अधुना पठामः। अग्रे वार्तिकं दृश्यते इणजादिभ्यः इत्यस्ति। तत्र इण् इति प्रथमान्तं भवति, अजादिभ्यः इति पञ्चम्यन्तं भवति। तत्र व्याख्याता कथयति वाच्येत्यर्थः। तत्र कथयति स्त्रियामित्येव, स्त्रियामिति भावः। कथयति आजिरित्यत्र अजेर्विभावमाशङ्क्याः बहुलमिति, एतद् मूले नास्ति। अत एव कोष्ठकेषु दृश्यते मम पुस्तके अयं पाठः। एवं खलु? तत्र अजादिभ्यः इण् इति वक्तव्यः धातुनिर्देशे। धात्वर्थनिर्देशः यद्यपि अत्र नोक्तः, परन्तु पूर्वं कृतप्रसङ्गद्वारा अत्र ग्राह्यम् अथवा व्याख्यानात् धात्वर्थनिर्देशः अत्र अवगन्तव्यः। तर्हि अजधातोः
इणजादिभ्यः इत्यनेन इण् इति प्रत्ययः अतोदाय इत्यनेन वृद्धिः भवति आज इ आजि इति भवति। तद् अजेर्व्यघञपोः इत्यनेन अत्र वीभावः प्राप्तः परन्तु बहुलग्रहणसामर्थ्यां न भवति इति व्याख्यात्रा यदुक्तं तद् अवगन्तव्यम्। एवमेव अतधातोः निर्देशाय इण् इति प्रत्ययः क्रियते, अतः आतिः इति सिद्ध्यति। सूत्रे पदाजाति गोपपदः सूत्रे एवं रीत्या क्व निर्देशः कृतः इति द्रष्टव्यं, सद्यः न स्मरन्नस्मि। व्याख्याता तत्त्वबोधिन्यां कथयति बाहुलकात् अजेर्वीभावो न। अस्तु, भवतु नाम। पदाज्जातिगोपहतेषु इति किमपि तत्र आज् इति शब्दः प्रयुक्तः वा इति, अथवा सूत्रान्तरे क्वचित् निर्दिष्टं वर्तते। इणा अपि धातवः निर्दिश्यन्ते, यद्यपि प्राचुर्यं नास्ति, अल्पाः एव धातवः इणा निर्दिष्टाः स्युः, परन्तु अस्ति तथा। सम्यक्। अग्रे प्रत्ययान्तरमपि उच्यमानं वर्तते धातोः अर्थनिर्देशाय, स च प्रत्ययः अग्रे उच्यते। तत्र ईं वपादिभ्यः इति, तत्र इ इति प्रथमान्तं, वपादिभ्यः इति पञ्चम्यन्तं। तत्र वप आदौ येषां ते वपादय, नाम केचन धातवः तेषां निर्देशार्थम् इ इति प्रत्ययः वक्तव्यः। व्याख्यातः वदति वाच्यति शेषः स्त्रियामित्येव। वपधातोः निर्देशाय इय प्रत्ययः उपधा वृद्धिः भवति, वापिः। वसधातोः इय प्रत्ययः उपधा वृद्धिः भवति, वासिः। कथयति इणः इत्यनुवृत्तीव सिद्धे इयग्रहणमनर्थकम् इत्यत आह स्वरे भेद इति मूले उक्तं खलु, स्वरे भेदः नित्यादिर्नित्यम् इति स्वरविशेषः इयविधेः फलम् इत्यर्थः। तच्च अग्रे पठनीयमस्ति। सम्यक्। ततः अग्रे इकृष्यादिभ्यः इति वार्तिकमस्ति। इका पुनः अयम् इक् गृहीतः वर्तते, वाच्यति शेषः। कृष्यादिभ्यः कृष्यादयः केचन धातवः वर्तन्ते, तेभ्यः इक् इति प्रत्ययः वक्तव्यः। एवं खलु। अयं धात्वर्थनिर्देशाय नास्ति। व्याख्याता कथयति कित्वान्न लघुपदगुणः। अयं तु कृतुप्रत्ययः एव। कृषिः गिरिः इति उच्यते। कृषधातोः कृषिः, गिर्धातोः गृनिगरणिधातोः गिरिः इति। सम्यक्। इति एतद् वार्तिकगतः विशेषः अत्र भवति। वस्तुतः तदेव व्याख्यानादेव इदं वक्तव्यम्। अत्र तत्त्वबोधिनिकारेण तु तथा न किमपि निर्दिष्टं वर्तते। सः तु साक्षात् अग्रे सूत्रमेव प्रविष्टवान्। बालमनोरमायाम् इतोपि कथयनस्ति खलु, कृषिरिति कित्वान्न लघुपदगुणः, गिरिरिति गृधातोः इक् कित्वान्न गुणः, रूत इद्धातोः इति इत्वेरपरत्वं क्व गिरिः इत्यत्र। अस्तु, तत्तु स्पष्टं, परन्तु धातोः निर्देशार्थम् इदं न, तत् कथं तद् व्याख्यानादित्येव वक्तव्यं वस्तुतः। परन्तु पूर्वं वार्तिकद्वयं यत् पठितम् इण् कृष्यादिभ्यः इणजादिभ्यः इङ्वपादिभ्यः इति, तत्र तु धातोः निर्देशार्थमेव वर्तते इति यद्यपि स्पष्टं नोक्तं, न च व्याख्यातरा उक्तं न च मूले उक्तम्। अतः भाष्यादिषु अथवा उद्ग्रन्थे अपि अयं विचारः सकृद्विचारणीयः स्यात्। सम्यक्। भवतु। अद्यतनपाठं वयम् अत्रैव उपसंहरामः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे उत्तरकृदन्तप्रकरणस्यास्य
अयं त्रयोदशः पाठः सम्पन्नतां गतः। अग्रिमे पाठे पुनः मिलामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।